प्रधानमंत्री नरेंद्र मोदी गतदिने जर्मनीदेशीयया चान्सलर् एङ्गेला मार्केलया सह वार्तां कृतवान्। अफगानिस्तान प्रकरणं सहितं द्विपक्षीय बहुपक्षीय क्षेत्रीय विषयेषु चर्चा अभवत्। केन्द्रीय सर्वकारः गुरुवासरे अफगान स्थितिम् अभिलक्ष्य सर्वराजनीतिकदलानां नेतृभिः सह चर्चां करिष्यति। अफगानिस्तान संकटे चर्चायै अद्य G7 देशानां महत्त्वपूर्णम् उपवेशनं भविष्यति। दृश्यश्रव्यसञ्चारतन्त्रमाध्यमेन एतद् उपवेशनं भविष्यति। अमेरिकीय राष्ट्रपतिः जो बाइडेनः अपि एतस्मिन् उपवेशने भागं ग्रहीष्यति। अफगानिस्ताने तालिबान नियन्त्रण अनन्तरं मानवाधिकाराणां गभीर उल्लङ्घनविषये संयुक्तराष्ट्र मानवाधिकार परिषदः अद्य विशेषसत्रम् आयोजितं भविष्यति। 89 देशानाम् अनुरोधे एतस्य सत्रस्य आयोजनं क्रियते। केन्द्रीय वित्तमन्त्री निर्मला सीतारमणः गतदिने नवदेहल्यां राष्ट्रियमुद्रीकरणकार्ययोजनायाः शुभारम्भं कृतवती। एतस्यां कार्ययोजनायां केन्द्रसर्वकारस्य तासां परिसम्पत्तीनां चिह्नाङ्कनं कृतम् अस्ति, यासां विक्रयणम् आगामि 4 वर्षेषु कर्तव्यम् अस्ति। टोक्यो नगरे अद्य पैरालम्पिक इति दिव्याङ्गजनानां क्रीडाकुम्भस्य शुभारम्भः भविष्यति। रियो पैरालम्पिक स्पर्धासु स्वर्णपदकविजेता मरियप्पन थंगवेलुः उद्घाटनसमारोहे भारतीयदलस्य ध्वजवाहकः भविष्यति। अभिवादये, अहमस्मि स्वयंप्रभा। अत्र भवतां सर्वेषां स्वागतं DD न्यूज़ वार्ताप्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेंद्र मोदी गतदिने जर्मनीदेशीयया चान्सलर् एङ्गेला मार्केलया सह वार्तां कृतवान्। अफगानिस्तान प्रकरणं सहितं द्विपक्षीय बहुपक्षीय क्षेत्रीय विषयेषु चर्चा अभवत्। उभौ नेतारौ अफगानिस्ताने परिवर्तितां स्थितिं सममेव एतस्य वैश्विकप्रभावम् अभिलक्ष्य चर्चां कृतवन्तौ। द्विपक्षीय प्रकरणेषु कोविड महामारी सम्बद्ध सहयोगः, जलवायुः, ऊर्जाकेन्द्रित विकास सहयोगः, व्यापारः, आर्थिक सम्बद्ध विषयाः सम्मिलिताः आसन्। प्रधानमन्त्री नरेंद्र मोदी चान्सलर् मार्केलः भारत जर्मनी सामरिक सहयोग दृढ़ता विषये प्रतिबद्धतां स्वीकृतवन्तौ। केन्द्रीय सर्वकारः गुरुवासरे अफगान स्थितिम् अभिलक्ष्य सर्वराजनीतिकदलानां नेतृभिः सह चर्चां करिष्यति। विदेशमन्त्री डॉक्टर S जयशंकरः ट्वीट माध्यमेन उक्तवान् यत् प्रधानमन्त्री नरेंद्र मोदी अफगानिस्तान विषये सर्वदलीय नेतृभिः सह चर्चायै विदेशमन्त्रालयं निर्दिष्टवान्। संसदीय कार्यमन्त्री प्रह्लाद जोशी उक्तवान् यत् गुरुवासरे प्रातः 11 वादने अफगानिस्तान प्रकरणे चर्चायै सर्वदलीय नेतारः आमन्त्रिताः सन्ति। सर्वेभ्यः नेतृभ्यः अस्मिन् विषये सूचना प्रदत्ता। चर्चायाम् उपस्थित्यै च सर्वदलीय नेतृभ्यः अनुरोधः कृतः। विदेशमन्त्रालयेन पुनः एकवारं स्पष्टीकृतं यत् अफगानिस्ताने भारतीय नागरिकाणां सुरक्षाविषयः भारतीय सर्वकारस्य प्राथमिकता अस्ति। अफगानिस्तान संकटे चर्चायै अद्य G7 देशानां महत्त्वपूर्णम् उपवेशनं भविष्यति। दृश्यश्रव्यसञ्चारतन्त्रमाध्यमेन एतद् उपवेशनं भविष्यति। एतस्मिन् उपवेशने अमेरिकी राष्ट्रपतिं जो बाइडेनं सहितं सर्वे सदस्यदेशीय नेतारः भागं ग्रहीष्यन्ति। अफगान नीतौ समन्वयनाय नागरिकाणां सुरक्षायै च चर्चा सम्भाविता। G7 देशानां नेतारः अफगान शरणार्थिभ्यः मानवीय सहायतां सहयोगं च प्रदानाय विचारविमर्शं करिष्यन्ति।
अफ़्घानिस्ताने तालिबान् नियन्त्रणानन्तरं मानवाधिकाराणां गभीर उल्लङ्घनविषये संयुक्तराष्ट्रमानवाधिकारपरिषदः अद्य विशेषसत्रम् आयोजितं भविष्यति। संयुक्तराष्ट्रेण उक्तं यत् 89 देशानाम् अनुरोधे एतस्य सत्रस्य आयोजनं क्रियते। विशेषसत्र आयोजनाय परिषदः 47 सदस्यदेशेषु 15 देशानां समर्थनम् आवश्यकम् अस्ति। संयुक्तराष्ट्रस्य अस्थायीसूची अनुसारेण ब्रिटेन फ्रांस देशाभ्यां सत्र आयोजनस्य प्रस्तावः समर्थितः। सममेव चीन रूस देशाभ्यां समर्थनं न प्राप्तम्। अमेरिका एतस्य प्रस्तावस्य समर्थदेशेषु न सम्मिलितः। अमेरिका अत्र पर्यवेक्षकदेशस्य रूपेण स्थितः। जाति आधारित जनगणनाम् उपलक्ष्य बिहारस्य एकः प्रतिनिधिमण्डलः प्रधानमन्त्रिणं नरेन्द्रमोदिनम् अमिलत्। बिहार प्रान्तीय 11 राजनीतिकदलानां प्रतिनिधिमण्डलेन बिहारस्य मुख्यमन्त्रिणः नीतीशकुमारस्य नेतृत्वे प्रधानमन्त्रिणा सह मन्त्रणां कृत्वा विज्ञापितं यत् जाति आधारित जनगणनया प्रत्येकः वर्गः लाभान्वितः भविष्यति। मन्त्रणा पश्चात् वार्ताहरान् सम्बोधयन् प्रधानमन्त्री नीतीशकुमारः उक्तवान् यत् प्रधानमन्त्रिणा सह बिहारस्य सर्वदलीयनेतॄणां सार्थकी चर्चा अभवत्। प्रधानमन्त्री नरेन्द्रमोदी ध्यानपूर्वकं सर्वपक्षान् शृणुवान्। मुख्यमन्त्री उक्तवान् यत् बिहार विधानसभायाम् एतस्मिन् विषये 2 वारं प्रस्तावः पारितः। सब लोगों ने जाति आधारित जनगणना के बारे में जो सब लोगों का एक मत है, हम सब लोगों का, पूरे बिहार के सभी पार्टियों का, तो उसी के बारे में उनको पूरी जानकारी, एक एक विषय और उसको डिटेल्स में कि कैसे 2019 में पास हुआ, 2020 में हुआ और किस तरह से हम लोग थे। तो हम लोगों को जितना इसके पक्ष में जो भी बात रखनी थी उतना हम लोगों ने कहा है। पीएम ने हम लोगों की बात पूरे तौर पर सुनी है, सब लोगों की बात सुनी। कोविड महामारीं विरुध्य भारतीय संघर्षः निरन्तरं दृढीभूतः। राष्ट्रव्यापी सूच्यौषध अभियानं सफलतापूर्वकं चलति। देशे साम्प्रतं यावत् 58,82,00,000 च सूच्यौषधानि वितरितानि। राष्ट्रीय टीकाकरण अभियाने गतदिने सायं 7:00 पर्यन्तं 58,00,000 सूच्यौषधानि जनेभ्यः प्रदत्तानि। केन्द्रीय वित्तमन्त्री निर्मला सीतारमणः गतदिने नवदेहल्यां राष्ट्रीय मुद्रीकरण कार्ययोजनायाः शुभारम्भं कृतवती। एतस्यां कार्ययोजनायां केन्द्रसर्वकारस्य तासां परिसम्पत्तीनां चिह्नाङ्कनं कृतम् अस्ति, यासां विक्रयणम् आगामि 4 वर्षेषु कर्तव्यम् अस्ति, यस्मिन् मार्ग, रेल, विमान, विद्युत्, वाष्पभण्डारण आदीनां सार्वकारिकसम्पत्तीनां विवरणम् उपलब्धं भविष्यति। एतेभ्यः क्षेत्रेभ्यः सर्वकारस्य 60 खर्बुदरूप्यकाणां सम्पत्तीनां विक्रयणस्य योजना अस्ति। एतस्याः सर्वकारीययोजनायाः प्रगतेः निरीक्षणाय एकस्य वेब् फलकस्य अपि निर्माणं कृतम् अस्ति। एतस्मिन् वेब् फलके शासकीयविभागानां मन्त्रालयानां च सम्पत्तीनां क्रयणे इच्छुकेभ्यः निवेशकेभ्यः सर्वाः सूचनाः उपलब्धाः सन्ति। स्वीय जन आशीर्वाद यात्रा अंतर्गतं केन्द्रीय सूचना प्रसारण मंत्री अनुराग ठाकुरः हमीरपुरं प्राप्तः। तत्र जनानाम् अभूतपूर्व स्वागतम् उत्साहं च दृष्ट्वा श्री ठाकुरः भावुकः अभवत्। स्वीय संबोधने श्री ठाकुरस्य भावुकतया अश्रुपातः जातः। जनाः निरन्तरं विजय उद्घोषं कृतवन्तः।
वोट के माध्यम से भी आशीर्वाद दिया होगा। 3 घंटे धूप में खड़े होकर गले लगाकर आशीर्वाद देना। मेरा कोई रिश्तेदार नहीं था, सगा संबंधी नहीं था, लेकिन इतना था उनको कि हमारे हिमाचल का बेटा आज मोदी सरकार में इस मुकाम पर पहुंच गया। टोक्यो नगरे अद्य पैरालम्पिक इति दिव्यांगजनानां क्रीडाकुम्भस्य शुभारम्भः भविष्यति। एतस्य उद्घाटनमपि विशेषविधिना भविष्यति। उद्घाटनसमारोहस्य ध्येयवाक्यम् अस्ति वी हैव विंग्स् इत्युक्ते वयं पक्षान् धारयामः। एतस्मिन् आयोजने 54 क्रीडकानां भारतीयदलं राष्ट्रस्य प्रतिनिधित्वं करिष्यति। रियो पैरालम्पिक स्पर्धासु स्वर्णपदक विजेता मरियप्पन थंगवेलुः उद्घाटनसमारोहे भारतीयदलस्य ध्वजवाहकः भविष्यति। भारतीयदले मरियप्पन थंगवेलुम् अतिरिच्य गत पैरालम्पिक स्पर्धासु स्वर्णपदक विजेता देवेन्द्र झाझरियाः, कुन्तक्षेपस्पर्धायां विजेता सन्दीप चौधरीः अपि सम्मिलितौ स्तः। प्रधानमंत्री नरेंद्र मोदी पैरालम्पिक स्पर्धानां प्रतिभागिभिः सह वार्तां कृत्वा तेषाम् उत्साहवर्धनं कृतवान्। प्रधानमंत्री दृश्यश्रव्यसञ्चारतन्त्रमाध्यमेन वार्तां कृतवान्। उक्तवान् यत् येन प्रकारेण टोक्यो ओलम्पिक स्पर्धासु प्रतिभागिनां देशवासिनः उत्साहवर्धनं कृतवन्तः, तेन प्रकारेण एव पैरालम्पिक स्पर्धा प्रतिभागिभिः सह देशवासिनः दृढ़तया उपस्थिताः सन्ति। वार्तासंस्करणमेतत् सम्पद्यते अधुना। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।